सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। देवदर्शनाय योग्यता। कदाचित् कश्चन राजा सभायाम् अवदत्, ईश्वरः क्व अस्ति इति यः वदेत् तस्मै योग्यम् उपायनं दास्यते इति। किन्तु कोऽपि एतस्य उत्तरं दातुं न अशक्नोत्। अतः राजा मन्त्रिणम् अवदत्, भवता एव एतस्य उत्तरं वक्तव्यं मासाभ्यन्तरे, अन्यथा भवतः शिरसः छेदः कारिष्यते मया इति। सप्ताहः अतीतः। राज्ञः प्रश्नस्य योग्यम् उत्तरं कथं दातव्यम् इति चिन्तयन् मन्त्री कदाचित् मार्गेण गच्छन् आसीत्। तावता अभिमुखम् आगतः कश्चन तीक्ष्णमतिः बालः तं नमस्कृत्य तस्य चिन्तायाः कारणम् अपृच्छत्। तदा मन्त्री राज्ञः प्रश्नं श्रावयित्वा अवदत्, एतस्य उत्तरम् अहं न जानामि, अतः प्राणानां रक्षणे कः उपायः इति चिन्तयन् अस्मि इति। तदा सः बालकः अवदत्, मन्त्रिवर्य, अलं चिन्तया, एतस्य उत्तरम् अहं राजानं वदिष्यामि, भवान् मां राजास्थानं नयतु इति। मन्त्री अनन्तरदिने तं बालं राजास्थानम् अनयत्। एषः बालः भवतः प्रश्नस्य उत्तरं दास्यति इति राजानम् उद्दिश्य अवदत् च। एषः बालः मम प्रश्नस्य उत्तरं कथं दद्यात् इति सन्देहं प्रकटितवान् राजा। बालः प्रतिवचनं किमपि अनुक्त्वा चषकमितं क्षीरम् आनायितवान्। भटाः क्षीरम् आनीय दत्तवन्तः। बालः शलाकया तत्र आलोडनम् अकरोत्। कांश्चन क्षणान् सः तथैव कुर्वन् अतिष्ठत्। तदा राजा अपृच्छत्, किम् एतत् क्रियते भवता इति। बालः अवदत्, क्षीरे नवनीतांशः भवति इति श्रूयते, तस्य अन्वेषणं करोमि इति। नवनीतं तु दध्नः मथनात् प्राप्यते, अतः आदौ क्षीरं दधिकरणीयं, ततः मथनं करणीयं, तदा एव नवनीतं प्राप्येत्, राजा अवदत्। तदा बालः अवदत्, महाराज, देवविषये अपि एवमेव, विना भक्तिं विना त्यागतपस्यादिकं च भगवान् न दृश्यते। वस्तुतः तु सः सर्वत्र वर्तते, किन्तु तस्य दर्शनाय काचित् योग्यता सम्पादनीया भवति इति। एतत् उत्तरं श्रुत्वा सन्तुष्टः राजा तस्मै बालकाय 100 सुवर्णनाणकानि दत्तवान्।